ईशुर्नधन्वन् प्रतिधीयते मतिर्बद्धसो न मातुरुपसर्ग्यूधनी उरुधारे वधुहे अग्र आयत्यस्य प्रतेष्वपि सोम इष्यते उपोमति पृच्यते सिच्यते मधुमन्द्राजिनी चोदते अन्तरासनी पवमानः सन्तनि प्रघ्नतामिव मधुमान्द्रभ्स परिवारमर्षति अभ्येवधूयु पवते परित्वचि श्रध्नीते न प्रीरदिते हृदयते हरिराक्रान्यजतः संयतो मदो नृम्णाशिशानो महिषो न शोभते उक्षामि माति प्रतियन्ति धेनवो देवस्य देवीरुपयन्ति निष्कृतम् अत्याक्रमीदर्जुनं भारमव्ययमल्कन्ननिक्तं परिसोमो अव्यताः अमृक्तेन रुषता वाससा हरिरमर्त्यो निर्निजान परिव्यताः दिवस्पृष्ठं बिरहणा निर्निजे कृतोपस्तरणं चम्मवोर्णभस्मयम् सूर्यस्येव रश्मयो द्रावयिनवो मत्सरासः प्रसुपः साकमीरतेः तन्तुन्ततं परिसर्गास आशवो नेन्द्राद्रिते पवते धाम किञ्चनाः सिन्धोरिव प्रवणे निम्न आशवो वृषच्युता मदासो गातुमाशताः शन्नो निवेशेः द्विपदे चतुष्पदे समे वाजाः सोमतिष्ठन्तु कृष्टया आनः पवस्व वसुमद्धिरण्यवदश्वावद्गोमद्यवमल्सुवीर्यम् यूयं हि सोमपितरो मम स्थन दिवो मूर्धाना प्रस्थिता वयस्कृता एते सोमा पवमानास इन्द्रं रथा इव प्रययुस्सातिमच्छा सुताः पवित्रमतियन्त्यव्यं हित्तवीव ब्रह्महरितो वृष्टिमच्छा इन्दवीन्द्राय बृहते पवस्व सुमृळीकोः अनवद्योरिषादाः भराचन्द्राणि गृणते वसूनि देवैर्द्यावा पृथिवी प्रावतन्नाः